श्रीगणेशाय नमः। अथ श्री महालक्ष्मी कवचम्। महालक्ष्म्याः प्रवक्ष्यामि कवचं सर्वकामदं सर्वपापप्रशमनं दुष्टव्याधिविनाशनं ग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनं पुत्रपौत्रप्रजननं विवाहप्रदमिष्टदं चोरारिहं च जपताम् अखिलेप्सितदायकं। सावधानमना भूत्वा शृणु त्वं शुकसत्तम। अनेकजन्मसंसिद्धि लभ्यं मुक्तिफलप्रदं धनधान्यमहाराज्य सर्वसौभाग्यकल्पकं सकृत्स्मरणमात्रेण महालक्ष्मीः प्रसीदति। क्षीराब्धिमध्ये पद्मानां कानने मणिमण्डपे तन्मध्ये सुस्थितां देवीं मनीषा जनसेवितां सुस्नातां पुष्पसुरभि कुटिलालकबन्धनां पूर्णेन्दुबिम्बवदनाम् अर्धचन्द्रललाटिकाम् इन्दीवरेक्षणां काम कोदण्डभ्रुवमीश्वरीं तिलप्रसवसंस्पर्धि नासिकालङ्कृतां श्रियां कुन्दकुड्मलदन्तालिं बन्धूकाधरपल्लवां दर्पणाकारविमल कपोलद्वितयोज्ज्वलां रत्नताटङ्ककलित कर्णद्वितयसुन्दरां माङ्गल्याभरणोपेतां कम्बुकण्ठीं जगत्प्रियां तारहारि मनोहारि कुचकुम्भविभूषितां रत्नाङ्गदादिललित करपद्मचतुष्टयां कमले च सुपत्राढ्ये ह्यभयं दधतीं वरं रोमराजिकलाचारु भुग्ननाभितलोदरीं पत्तवस्त्रसमुद्भासि सुनितम्बादिलक्षणां काञ्चनस्तम्भविभ्राजद् वरजानूरुशोभितां स्मरकालिका गर्वहारि जम्भां हरिप्रियां कमठी पृष्ठसदृश पादाब्जां चन्द्रसन्निभां पङ्कजोद्दरलावण्य सुन्दराङ्घ्रितलां श्रियं सर्वाभरणसंयुक्तां सर्वलक्षणलक्षितां पितामहमहाप्रीतां नित्यतृप्तां हरिप्रियां नित्यं कारुण्यललितां कस्तूरीलेपिताङ्गिकां सर्वमन्त्रमयीं लक्ष्मीं श्रुतिशास्त्रस्वरूपिणीं परब्रह्ममयीं देवीं पद्मनाभकुटुम्बिनीम् एवं ध्यात्वा महालक्ष्मीं पठेत्तत्कवचं परम्। एकं न्यं च नतिक्षमं मम परं चाकुञ्च्य पदाम्बुजं मध्ये विष्टरपुण्डरीकमभयं विन्यस्तहस्ताम्बुजं त्वां पश्येम निषेदुषीमनुकलं कारुण्यकूलङ्कष स्फारापाङ्गतरङ्गमम्ब मधुरं मुग्धं मुखं बिभ्रतीं महालक्ष्मीः शिरः पातु ललाटं मम पङ्कजा कर्णे रक्षेद्रमा पातु नयने नलिनालया नासिकां वदादम्बा वाचं वाग्रूपिणी मम दन्तानवतु जिह्वां क्षीरधरोष्ठं हरिप्रिया चुबुकं पातु वरदा गलं गन्धर्वसेविता वक्षः कुक्षिं करौ पायुं पृष्ठमभ्याद्रमाश्वयं कटिमूरुद्वयं जानु जङ्घं पातु रमा मम सर्वाङ्गमिन्द्रियं प्राणान् पायादायासहारिणी सप्तधातून् स्वयं चापि रक्तं शुक्रं मनो मम ज्ञानं बुद्धिं महोत्साहं। सर्वं मे पातु पङ्कजा। मया कृतं च यत्किञ्चित् तत्सर्वं पातु सेन्दिरा। ममायुर्वतात् लक्ष्मीः भार्यां पुत्राश्च पुत्रिका। मित्राणि पातु सततम् अखिलानि हरिप्रिया। पातकं नाशयेत् लक्ष्मीः महारिष्टं हरेद्रमा। ममारिनाशनार्थाय माया मृत्युं जयेद्बलं। सर्वाभीष्टं तु मे दद्यात् पातु मां कमलालया। य इदं कवचं दिव्यं रमात्मा प्रयतः पठेत् सर्वसिद्धिमवाप्नोति। सर्वरक्षां तु शाश्वतीं दीर्घायुष्मान् भवेन्नित्यं। सर्वसौभाग्यकल्पकं सर्वज्ञः सर्वदर्शी च सुखदश्च शुभोज्ज्वलः। सुपुत्रो गोपतिः श्रीमान् भविष्यति न संशयः। तद्गृहे न भवेद् ब्रह्मन् दारिद्र्यदुरितादिकं। नाग्निना दह्यते गेहं न चोराद्यैश्च पीड्यते। भूतप्रेतपिशाचाद्याः संत्रस्ता यान्ति दूरतः। लिखित्वा स्थापयेद् यत्र तत्र सिद्धिर्भवेद्ध्रुवं। नापमृत्युमवाप्नोति देहान्ते मुक्तिभाग् भवेत्। आयुष्यं पौष्टिकं मेध्यं धान्यं दुःस्वप्ननाशनं। प्रजाकरं पवित्रं च दुर्भिक्षर्तिविनाशनं। चित्तप्रसादजननं महामृत्युप्रशान्तिदं। महारोगज्वरहरं ब्रह्महत्यादिशोधनं। महाधनप्रदं चैव पठितव्यं सुखार्थिभिः। धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूं। विद्यार्थी लभते विद्यां पुत्रार्थी गुणवत्सुतं। राज्यार्थी राज्यमाप्नोति सत्यमुक्तं मया शुक। एतद्देव्याः प्रसादेन शुकः कवचमाप्तवान्। कवचानुग्रहेणैव सर्वान् कामान् वापसः। अथ श्री अष्टलक्ष्मी स्तोत्रम्। सुमनस वन्दित सुन्दरि माधवि चन्द्र सहोदरि हेममये। मुनिगण मण्डित मोक्षप्रदायिनि मञ्जुल भाषिणि वेदनुते। पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते। जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये। क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते। मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते। जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये। सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते। भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते। जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये। रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते। हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते। जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि। रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वर सप्तभूषित गाननुते सकल सुरासुर देव मुनीश्वर मानव वंदित पादयुते जय जय हे मधुसूदन कामिनि संतान लक्ष्मी त्वं पालय मां। जय कमलासनि सद्गतिदायिनि ज्ञान विकासिनि गानमये अनुदिनमर्चित कुंकुम धूसर भूषित वासित वाद्यनुते कनकधरास्तुति वैभव वंदित शंकर देशिक मान्य पदे जय जय हे मधुसूदन कामिनि विजय लक्ष्मी सदा पालय मां। प्रणत सुरेश्वरी भारती भार्गवी शोक विनाशिनि रत्नमये मणिमय भूषित कर्ण विभूषण शांति समावृत हास्य मुखे नवनिधि दायिनि कलिमल हारिणि कामित फल प्रद हस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मी सदा पालय मां। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुभिनाद सुपूर्णमये घुम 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 शंखनिनाद सुवाद्यनुते वेद पुराणेतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मी रूपेण पालय माम्। अथ श्री सूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपभये श्रीर्मा देवीरजुषतां कांशोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपभये श्रियां मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लीतवस मे गृहे निच देवी मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री कुलदेवी मंत्र स्तोत्र। ॐ ह्रीं कुलदेवतायै मम अनिष्टं निवारय निवारय मनोवाञ्छितं साधय साधय धनधान्य समृद्धिं मे देहि देहि प्रसीद प्रसीद ऐं फट् स्वाहा। ॐ नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिक ज्ञान प्रकाशिनी। वंदे श्री कुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि संपूर्ण जगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेव प्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्री महालक्ष्मी कुलदेव्यार्पणमस्तु। महालक्ष्म्याः प्रवक्ष्यामि कवचं सर्वकामदं सर्वपापप्रशमनं दुष्टव्याधिविनाशनं ग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनं पुत्रपौत्रप्रजननं विवाहप्रदमिष्टदं चोरारिहं च जपताम् अखिलेप्सितदायकं। सावधानमना भूत्वा शृणु त्वं सुखसत्तम। अनेकजन्मसंसिद्धि लभ्यं मुक्तिफलप्रदं धनधान्यमहाराज्य सर्वसौभाग्यकल्पकं। सकृत्स्मरणमात्रेण महालक्ष्मीः प्रसीदति। क्षीराब्धिमध्ये पद्मानां कानने मणिमण्डपे तन्मध्ये सुस्थितां देवीं मनीषा जनसेवितां। सुस्नातां पुष्पसुरभि कुटिलालकबन्धनां पूर्णेन्दुबिम्बवदनाम् अर्धचन्द्रललाटिकाम् इन्दीवरेक्षणां काम कोदण्डभ्रुवमीश्वरीं। तिलप्रसवसंस्परधि नासिकालङ्कृतां श्रियां कुन्दकुड्मलदन्तालिं बन्धूकाधरपल्लवां दर्पणाकारविमल कपोलद्वितयोज्ज्वलां रत्नताटङ्ककलित कर्णद्वितयसुन्दरां माङ्गल्याभरणोपेतां कम्बुकण्ठीं जगत्प्रियां तारहारि मनोहारि कुचकुम्भविभूषितां रत्नाङ्गदादिललित करपद्मचतुष्टयां कमले च सुपत्राढ्ये ह्यभयं दधतीं वरं रोमराजिकलाचारु भुग्ननाभितलोदरीं पत्तवस्त्रसमुद्भासि सुनितम्बादिलक्षणां काञ्चनस्तम्भविभ्राजद् वरजानूरुशोभितां स्मरकालिकागर्वहारि जम्भां हरिप्रियां कमठीपृष्ठसदृश पादाब्जां चन्द्रसन्निभां पङ्कजोद्दरलावण्य सुन्दराङ्घ्रितलां श्रियं सर्वाभरणसंयुक्तां सर्वलक्षणलक्षितां पितामहमहाप्रीतां नित्यतृप्तां हरिप्रियां नित्यं कारुण्यललितां कस्तूरीलेपिताङ्गिकां सर्वमन्त्रमयीं लक्ष्मीं श्रुतिशास्त्रस्वरूपिणीं परब्रह्ममयीं देवीं पद्मनाभकुटुम्बिनीं एवं ध्यात्वा महालक्ष्मीं पठेत्तत्कवचं परम्। एकम्यं च नतिक्षमं मम परं चाकुञ्च्यपदाम्बुजं मध्ये विष्टरपुण्डरीकमभयं विन्यस्तहस्ताम्बुजं त्वां पश्येम निषेदुषीमनुकलं कारुण्यकूलङ्कष स्फारापाङ्गतरङ्गमम्ब मधुरं मुग्धं मुखं बिभ्रतीं महालक्ष्मीः शिरः पातु ललाटं मम पङ्कजा कर्णे रक्षेद्रमा पातु नयने नलिनालया नासिकां वदादम्बा वाचं वाग्रूपिणी मम दन्तानवतु जिह्वां क्षीरधरोष्ठं हरिप्रिया चुबुकं पातु वरदा गलं गन्धर्वसेविता वक्षः कुक्षिं करौ पायुं पृष्ठमभ्याद्रमा स्वयं कटिमूरुद्वयं जानु जङ्घं पातु रमा मम सर्वाङ्गमिन्द्रियं प्राणान् पायादायासहारिणी सप्तधातून् स्वयं चापि रक्तं शुक्रं मनो मम ज्ञानं बुद्धिं महोत्साहं सर्वं मे पातु पङ्कजा मया कृतं च यत्किञ्चित् तत्सर्वं पातु सेन्दिरा ममायुर्वतात् लक्ष्मीः भार्यां पुत्राश्च पुत्रिका मित्राणि पातु सततम् अखिलानि हरिप्रिया पातकं नाशयेत् लक्ष्मीः महारिष्टं हरेद्रमा ममारिनाशनार्थाय माया मृत्युञ्जयेद्बलं सर्वाभीष्टं तु मे दद्यात् पातु मां कमलालया। य इदं कवचं दिव्यं रमात्मा प्रयतः पठेत् सर्वसिद्धिमवाप्नोति सर्वरक्षां तु शाश्वतीं दीर्घायुष्मान् भवेन्नित्यं सर्वसौभाग्यकल्पकं सर्वज्ञः सर्वदर्शी च सुखदश्च शुभोज्ज्वलः सुपुत्रो गोपतिः श्रीमान् भविष्यति न संशयः। तद्गृहे न भवेद्ब्रह्मन् दारिद्र्यदुरितादिकं नाग्निना दह्यते गेहं न चोराद्यैश्च पीड्यते भूतप्रेतपिशाचाद्याः संत्रस्ता यान्ति दूरतः। लिखित्वा स्थापयेद्यत्र तत्र सिद्धिर्भवेद्ध्रुवं। नापमृत्युमवाप्नोति देहान्ते मुक्तिभाग् भवेत्। आयुष्यं पौष्टिकं मेध्यं धान्यं दुःस्वप्ननाशनं प्रजाकरं पवित्रं च दुर्भिक्षर्तिविनाशनं चित्तप्रसादजननं महामृत्युप्रशान्तिदं महारोगज्वरहरं ब्रह्महत्यादिशोधनं महाधनप्रदं चैव पठितव्यं सुखार्थिभिः। धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूं विद्यार्थी लभते विद्यां पुत्रार्थी गुणवत्सुतं राज्यार्थी राज्यमाप्नोति सत्यमुक्तं मया शुक। एतद्देव्याः प्रसादेन शुकः कवचमाप्तवान्। कवचानुग्रहेणैव सर्वान् कामान् वापसः। अथ श्री अष्टलक्ष्मी स्तोत्रम्। सुमनस वन्दित सुन्दरि माधवि चन्द्र सहोदरि हेममये मुनिगण मण्डित मोक्ष प्रदायिनि मञ्जुल भाषिणि वेदनुते पंकजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवी भार्गवी मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषितगाननुते सकलसुरासुरदेवमुनीश्वर मानववन्दितपादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चितकुङ्कुमधूसर भूषितवासितवाद्यनुते कनकधरास्तुतिवैभववन्दित शङ्करदेशिकमान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम्। प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुभिनाद सुपूर्णमये घुम घुम घुं घुम घुं घुम घुं घुम शङ्खनिनाद सुवाद्यनुते वेदपुराणेतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मी रूपेण पालय माम्। अथ श्री सूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपभये श्रीर्मा देवीरजुषतां कांसोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियां मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लीतवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री कुलदेवी मंत्र स्तोत्र। ॐ ह्रीं कुलदेवतायै मम अनिष्टं निवारय निवारय मनोवाञ्छितं साधय साधय धनधान्य समृद्धिं मे देहि देहि प्रसीद प्रसीद ऐं फट् स्वाहा। ॐ नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिक ज्ञान प्रकाशिनी वंदे श्री कुलपूज्या। कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्ति समुद्भूता त्वया हि सम्पूर्ण जगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेव प्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्री महालक्ष्मी कुलदेव्यार्पणमस्तु। महालक्ष्म्याः प्रवक्ष्यामि कवचं सर्वकामदं सर्वपापप्रशमनं दुष्टव्याधिविनाशनं ग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनं पुत्रपौत्रप्रजननं विवाहप्रदमिष्टदं चोरारिहं च जपताम् अखिलेप्सितदायकं। सावधानमना भूत्वा शृणु त्वं सुखसत्तम अनेकजन्मसंसिद्धि लभ्यं मुक्तिफलप्रदं धनधान्यमहाराज्य सर्वसौभाग्यकल्पकं सकृत्स्मरणमात्रेण महालक्ष्मीः प्रसीदति। क्षीराब्धिमध्ये पद्मानां कानने मणिमण्डपे तन्मध्ये सुस्थितां देवीं मनीषा जनसेवितां सुस्नातां पुष्पसुरभि कुटिलालकबन्धनां पूर्णेन्दुबिम्बवदनाम् अर्धचन्द्रललाटिकाम् इन्दीवरेक्षणां काम कोदण्डभ्रुवमीश्वरीं तिलप्रसवसंस्पर्धि नासिकालङ्कृतां श्रियां कुन्दकुड्मलदन्तालिं बन्धूकाधरपल्लवां दर्पणाकारविमल कपोलद्वितयोज्ज्वलां रत्नताटङ्ककलित कर्णद्वितयसुन्दरां माङ्गल्याभरणोपेतां कम्बुकण्ठीं जगत्प्रियां तारहारि मनोहारि कुचकुम्भविभूषितां रत्नाङ्गदादिललित करपद्मचतुष्टयां कमले च सुपत्राढ्ये ह्यभयं दधतीं वरं रोमराजिकलाचारु भुग्ननाभितलोदरीं पत्तवस्त्रसमुद्भासि सुनितम्बादिलक्षणां काञ्चनस्तम्भविभ्राजद् वरजानूरुशोभितां स्मरकालिका गर्वहारि जम्भां हरिप्रियां कमठी पृष्ठसदृश पादाब्जां चन्द्रसन्निभां पङ्कजोदरलावण्य सुन्दराङ्घ्रितलां श्रियं सर्वाभरणसंयुक्तां सर्वलक्षणलक्षितां पितामहमहाप्रीतां नित्यतृप्तां हरिप्रियां नित्यं कारुण्यललितां कस्तूरीलेपिताङ्गिकां सर्वमन्त्रमयीं लक्ष्मीं श्रुतिशास्त्रस्वरूपिणीं परब्रह्ममयीं देवीं पद्मनाभकुटुम्बिनीम् एवं ध्यात्वा महालक्ष्मीं पठेत्तत्कवचं परम्। एकं न्यं च नतिक्षमं मम परं चाकुञ्च पदाम्बुजं मध्ये विष्टरपुण्डरीकमभयं विन्यस्तहस्ताम्बुजं त्वां पश्येम निषेदुषीमनुकलं कारुण्यकूलङ्कष स्फारापाङ्गतरङ्गमम्ब मधुरं मुग्धं मुखं बिभ्रतीं महालक्ष्मीः शिरः पातु ललाटं मम पङ्कजा कर्णे रक्षेद्रमा पातु नयने नलिनालया नासिकां वदादम्बा वाचं वाग्रूपिणी मम दन्तानवतु जिह्वां क्षीरधरोष्ठं हरिप्रिया चुबुकं पातु वरदा गलं गन्धर्वसेविता वक्षः कुक्षिं करौ पायुं पृष्ठमभ्याद्रमा स्वयं कटिमूरुद्वयं जानु जङ्घं पातु रमा मम सर्वाङ्गमिन्द्रियं प्राणान् पायादायासहारिणी सप्तधातून् स्वयं चापि रक्तं शुक्रं मनो मम ज्ञानं बुद्धिं महोत्साहं सर्वं मे पातु पङ्कजा मया कृतं च यत्किञ्चित् तत्सर्वं पातु सेन्दिरा ममायुर्वतात् लक्ष्मीः भार्यां पुत्राश्च पुत्रिका मित्राणि पातु सततम् अखिलानि हरिप्रिया पातकं नाशयेत् लक्ष्मीः महारिष्टं हरेद्रमा ममारिनाशनार्थाय माया मृत्युं जयेद्बलं सर्वाभीष्टं तु मे दद्यात् पातु मां कमलालया। य इदं कवचं दिव्यं रमात्मा प्रयतः पठेत् सर्वसिद्धिमवाप्नोति सर्वरक्षां तु शाश्वतीं दीर्घायुष्मान् भवेन्नित्यं सर्वसौभाग्यकल्पकं सर्वज्ञः सर्वदर्शी च सुखदश्च शुभोज्ज्वलः सुपुत्रो गोपतिः श्रीमान् भविष्यति न संशयः। तद्गृहे न भवेद् ब्रह्मन् दारिद्र्यदुरितादिकं नाग्निना दह्यते गेहं न चोराद्यैश्च पीड्यते भूतप्रेतपिशाचाद्याः संत्रस्ता यान्ति दूरतः। लिखित्वा स्थापयेद्यत्र तत्र सिद्धिर्भवेद्ध्रुवं नापमृत्युमवाप्नोति देहान्ते मुक्तिभाग् भवेत्। आयुष्यं पौष्टिकं मेध्यं धान्यं दुःस्वप्ननाशनं प्रजाकरं पवित्रं च दुर्भिक्षर्तिविनाशनं चित्तप्रसादजननं महामृत्युप्रशान्तिदं महारोगज्वरहरं ब्रह्महत्यादिशोधनं महाधनप्रदं चैव पठितव्यं सुखार्थिभिः। धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूं विद्यार्थी लभते विद्यां पुत्रार्थी गुणवत्सुतं राज्यार्थी राज्यमाप्नोति सत्यमुक्तं मया शुक। एतद्देव्याः प्रसादेन शुकः कवचमाप्तवान् कवचानुग्रहेणैव सर्वान् कामान् वापसः। अथ श्री अष्टलक्ष्मी स्तोत्र। सुमनस वंदित सुंदरी माधवी चंद्र सहोदरी हेममये मुनिगण मंडित मोक्ष प्रदायिनी मंजुल भाषिणी वेदनुते पंकजवासिनी देव सुपूजित सद्गुणवर्षिणि शान्तियुते। जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। अहि कलि कल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते। जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवी भार्गवी मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते। जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते। जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषितगाननुते सकलसुरासुरदेवमुनीश्वर मानववन्दितपादयुते। जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चित कुङ्कुमधूसर भूषितवासितवाद्यनुते कनकधरास्तुति वैभववन्दित शङ्करदेशिकमान्यपदे। जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम्। प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते। जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम्। धिमि धिमि धिन्धिमि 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 दुन्दुभिनादसुपूर्णमये घुम घुम घुं घुम घुं घुम घुं घुम शङ्खनिनादसुवाद्यनुते वेदपुराणेतिहाससुपूजित वैदिकमार्गप्रदर्शयुते। जय जय हे मधुसूदन कामिनि धनलक्ष्मी रूपेण पालय माम्। अथ श्री सूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपभये श्रीर्मा देवीरजुषतां कांशोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं। श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये। लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थौ वृक्षोऽथ बिल्वः। तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम्। अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियां। मनसः काममाकूतिं वाचः सत्यमशीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिक्लीतवस मे गृहे। निच देवी मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह। तां आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं। श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री कुलदेवी मंत्र स्तोत्र। ॐ ह्रीं कुलदेवतायै मम अनिष्टं निवारय निवारय। मनोवाञ्छितं साधय साधय। धनधान्य समृद्धिं मे देहि देहि। प्रसीद प्रसीद। ऐं फट् स्वाहा। ॐ नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिक ज्ञान प्रकाशिनी। वंदे श्री कुलपूज्या कुलाम्बा कुलरक्षिणी। वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि सम्पूर्ण जगत्। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेव प्रियङ्करी बालानां हितकारिणी। कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी। प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत्। तस्य वृद्धिकुले जातः। प्रसन्ना परमेश्वरी कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीमहालक्ष्मी कुलदेव्यार्पणमस्तु। महालक्ष्म्याः प्रवक्ष्यामि कवचं सर्वकामदं सर्वपापप्रशमनं दुष्टव्याधिविनाशनं ग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनं पुत्रपौत्रप्रजननं विवाहप्रदमिष्टदं चोरारिहं च जपताम् अखिलेप्सितदायकं। सावधानमना भूत्वा शृणु त्वं सुखसत्तम अनेकजन्मसंसिद्धि लभ्यं मुक्तिफलप्रदं धनधान्यमहाराज्य सर्वसौभाग्यकल्पकं सकृत्स्मरणमात्रेण महालक्ष्मीः प्रसीदति। क्षीराब्धिमध्ये पद्मानां कानने मणिमण्डपे तन्मध्ये सुस्थितां देवीं मनीषा जनसेवितां सुस्नातां पुष्पसुरभि कुटिलालकबन्धनां पूर्णेन्दुबिम्बवदनाम् अर्धचन्द्रललाटिकाम् इन्दीवरेक्षणां काम कोदण्डभ्रुवमीश्वरीं तिलप्रसवसंस्पर्धि नासिकालङ्कृतां श्रियां कुन्दकुड्मलदन्तालिं बन्धूकाधरपल्लवां दर्पणाकारविमल कपोलद्वितयोज्ज्वलां रत्नताटङ्ककलित कर्णद्वितयसुन्दरां माङ्गल्याभरणोपेतां कम्बुकण्ठीं जगत्प्रियां तारहारि मनोहारि कुचकुम्भविभूषितां रत्नाङ्गदादिललित करपद्मचतुष्टयां कमले च सुपत्राढ्ये ह्यभयं दधतीं वरं रोमराजिकलाचारु भुग्ननाभितलोदरीं पत्तवस्त्रसमुद्भासि सुनितम्बादिलक्षणां काञ्चनस्तम्भविभ्राजद् वरजानूरुशोभितां स्मरकालिकागर्वहारि जम्भां हरिप्रियां कमठीपृष्ठसदृश पादाब्जां चन्द्रसन्निभां पङ्कजोदरलावण्य सुन्दराङ्घ्रितलां श्रियं सर्वाभरणसंयुक्तां सर्वलक्षणलक्षितां पितामहमहाप्रीतां नित्यतृप्तां हरिप्रियां नित्यं कारुण्यललितां कस्तूरीलेपिताङ्गिकां सर्वमन्त्रमयीं लक्ष्मीं श्रुतिशास्त्रस्वरूपिणीं परब्रह्ममयीं देवीं पद्मनाभकुटुम्बिनीम् एवं ध्यात्वा महालक्ष्मीं पठेत्तत्कवचं परम्। एकं न्यं च नतिक्षमं मम परं चाकुञ्च्य पदाम्बुजं मध्ये विष्टरपुण्डरीकमभयं विन्यस्तहस्ताम्बुजं त्वां पश्येम निषेदुषीमनुकलं कारुण्यकूलङ्कष स्फारापाङ्गतरङ्गमम्ब मधुरं मुग्धं मुखं बिभ्रतीं महालक्ष्मीः शिरः पातु ललाटं मम पङ्कजा कर्णे रक्षेद्रमा पातु नयने नलिनालया नासिकां वदादम्बा वाचं वाग्रूपिणी मम दन्तानवतु जिह्वां क्षीरधरोष्ठं हरिप्रिया चुबुकं पातु वरदा गलं गन्धर्वसेविता वक्षः कुक्षिं करौ पायुं पृष्ठमभ्याद्रमाश्वयं कटिमूरुद्वयं जानु जङ्घं पातु रमा मम सर्वाङ्गमिन्द्रियं प्राणान्। पायादायासहारिणी सप्तधातून् स्वयं चापि रक्तं शुक्रं मनो मम ज्ञानं बुद्धिं महोत्साहं सर्वं मे पातु पङ्कजा। मया कृतं च यत्किञ्चित् तत्सर्वं पातु सेन्दिरा। ममायुर्वतात् लक्ष्मीः भार्यां पुत्राश्च पुत्रिका मित्राणि पातु सततम् अखिलानि हरिप्रिया। पातकं नाशयेत् लक्ष्मीः महारिष्टं हरेद्रमा। ममारिनाशनार्थाय माया मृत्युं जयेद्बलं सर्वाभीष्टं तु मे दद्यात् पातु मां कमलालया। य इदं कवचं दिव्यं रमात्मा प्रयतः पठेत् सर्वसिद्धिमवाप्नोति सर्वरक्षां तु शाश्वतीं दीर्घायुष्मान् भवेन्नित्यं सर्वसौभाग्यकल्पकं सर्वज्ञः सर्वदर्शी च सुखदश्च शुभोज्ज्वलः। सुपुत्रो गोपतिः श्रीमान् भविष्यति न संशयः। तद्गृहे न भवेद् ब्रह्मन् दारिद्र्यदुरितादिकं नाग्निना दह्यते गेहं न चोराद्यैश्च पीड्यते। भूतप्रेतपिशाचाद्याः संत्रस्ता यान्ति दूरतः। लिखित्वा स्थापयेद् यत्र तत्र सिद्धिर्भवेद्ध्रुवं नापमृत्युमवाप्नोति देहान्ते मुक्तिभाग् भवेत्। आयुष्यं पौष्टिकं मेध्यं धान्यं दुःस्वप्ननाशनं प्रजाकरं पवित्रं च दुर्भिक्षर्तिविनाशनं चित्तप्रसादजननं महामृत्युप्रशान्तिदं महारोगज्वरहरं ब्रह्महत्यादिशोधनं महाधनप्रदं चैव पठितव्यं सुखार्थिभिः। धनार्थी धनमाप्नोति विवाहार्थी लभेद्वधूं विद्यार्थी लभते विद्यां पुत्रार्थी गुणवत्सुतं राज्यार्थी राज्यमाप्नोति सत्यमुक्तं मया शुक। एतद्देव्याः प्रसादेन शुकः कवचमाप्तवान्। कवचानुग्रहेणैव सर्वान् कामान् वापसः। अथ श्री अष्टलक्ष्मी स्तोत्रम्। सुमनस वन्दित सुन्दरि माधवि चन्द्र सहोदरि हेममये मुनिगण मण्डित मोक्ष प्रदायिनि मञ्जुल भाषिणि वेदनुते। पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते। मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवी भार्गवी मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते। भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते। हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते। जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वर सप्तभूषित गाननुते। सकल सुरासुर देव मुनीश्वर मानव वंदित पादयुते। जय जय हे मधुसूदन कामिनि संतान लक्ष्मी त्वं पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञान विकासिनि गानमये अनुदिनमर्चित कुंकुम धूसर भूषित वासित वाद्यनुते। कनकधरास्तुति वैभव वंदित शंकर देशिक मान्य पदे। जय जय हे मधुसूदन कामिनि विजय लक्ष्मी सदा पालय माम्। प्रणत सुरेश्वरी भारती भार्गवी शोक विनाशिनि रत्नमये मणिमय भूषित कर्ण विभूषण शांति समावृत हास्य मुखे। नवनिधि दायिनि कलिमल हारिणि कामित फल प्रद हस्तयुते। जय जय हे मधुसूदन कामिनि विद्यालक्ष्मी सदा पालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुभिनाद सुपूर्णमये। घुम घुम घुं घुम घुं घुम घुं घुम शंखनिनाद सुवाद्यनुते। वेद पुराणेतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते। जय जय हे मधुसूदन कामिनि धनलक्ष्मी रूपेण पालय माम्। अथ श्री श्री सूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरणमयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपभये श्रीर्मा देवीरजुषतां कांशोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायां तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपभये श्रियां। मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं। आपः सृजन्तु स्निग्धानि चिक्लीतवस मे गृहे। निच देवी मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह। तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं। श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री कुलदेवी मंत्र स्तोत्र। ॐ ह्रीं कुलदेवतायै मम अनिष्टं निवारय निवारय मनोवाञ्छितं साधय साधय धनधान्य समृद्धिं मे देहि देहि प्रसीद प्रसीद ऐं फट् स्वाहा। ॐ नमस्ते श्री कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिक ज्ञान प्रकाशिनी। वंदे श्री कुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्ति समुद्भूता त्वया हि संपूर्ण जगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेव प्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्निमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवां। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्री महालक्ष्मी कुलदेव्यार्पणमस्तु।